अभिवादये अहमस्मि रेखा अत्र भवतां भवतीनां च स्वागतं डीडी न्यूज वार्ता प्रसारणेस्मिन् अथ वार्ताः प्रधानमंत्री नरेन्द्र मोदी अद्य राजधान्यां दिल्ल्यां प्रथमान्ताराष्ट्रिय जैव वैविध्य सम्मेलनस्य उद्घाटनं करिष्यति। अत्र षष्टि देशानां नवशतं प्रतिनिधयः आनुवांशिक संसाधन संरक्षण विषये चर्चां करिष्यन्ति। दीपावलीतः राष्ट्रिय राजधान्यां प्रदूषणं सर्वोच्च स्तरे अस्ति। एतद् विषये चर्चार्थं उपराज्यपालेन नजीव जंगेन उच्चस्तरीयोपवेशनम् आहूतम्। अत्रांतरे पर्यावरण मन्त्रिणा अनिल दवे वर्येण अपि चतुः प्रतिवेशि राज्यानां पर्यावरण मन्त्रिणाम् उपवेशनं सोमवासरे आहूतम् अस्ति। उत्तर प्रदेशे भारतीय जनता पार्टी इत्यनेन विधानसभा निर्वाचनार्थं परिवर्तन यात्रायाः आरम्भः कृतः। भाजपा दलाध्यक्षेन अमित शाहेन सहारनपुरतः कृतारम्भ यात्रा आगामी मासस्य चतुर्विंश दिनांक पर्यन्तं 17,000 किलोमीटर मितस्य मार्गे प्रचलिष्यति। उत्तर प्रदेशे समाजवादी पार्टी इत्यस्य रजत जयंती समारोहः समायोजितः। दले ऐक्य प्रयासस्य मध्ये मुख्यमंत्रिणा अखिलेश यादवेन स्वीय विरोधिषु व्यंग्य बाणाः वर्षिताः। अस्य मासस्य अष्टमे दिनांके अमेरिकायां राष्ट्रपति पदस्य निर्वाचनं भविष्यति। एतदर्थं प्रचाराभियानं चरम सीम्नि वर्तते। निर्वाचनाय निर्णायक राज्येषु अन्यतम राज्ये फ्लोरिडायां हिलेरी ट्रम्पयोर् मध्ये तीक्ष्ण स्पर्धा भविष्यति इति आशास्यते। सम्प्रति द्रुतवार्ताः। ओआरओपी इति समानपद समान निवृत्ति वेतन प्रकरणे रक्षामन्त्रिणा मनोहर पर्रिकरेण उदीरितं यत् एतल्लाभः 95% सैन्यकर्मिभ्यः अध्यावधि प्रापितः। आगामी मासद्वये शेषकर्मिभ्योऽपि एतल्लाभः प्रापयिष्यते। केन्द्रीय गृहराज्यमन्त्रिणा किरण रिजिजुवर्येण प्रोक्तं यत् प्राक्तन सैनिकस्य रामकिशन ग्रेवालस्य आत्महत्या प्रकरणस्य अन्वीक्षणकार्ये कापि राजनीतिः नहि समुचिता, यतोहि एतन्विना प्रशासनस्य आलोचना भवितुं शक्यते। केन्द्रीय गृहमन्त्रिणा राजनाथ सिंहेन दिल्ली नागा छात्र संघस्य वार्षिक समारोहं सम्बोधयता प्रोक्तं यत् विगत वर्षद्वये नागा शान्ति सम्भाषणे महत्वाधायी प्रगतिः सञ्जाता। तेन आशा प्रकटिता यत् समस्यायाः अस्याः शीघ्र समाधानं भविष्यति। केन्द्रीय सूचना प्रसारण मन्त्री वेंकैया नायडू न्यगादीत् यत् सञ्चार माध्यमानां स्वातन्त्र्यम् आवश्यकं, परं राष्ट्रस्य सुरक्षा अधिका महत्वाधायिनी। चेन्नई नगरे वार्ताहरैः सह सम्भाषणे तेन उदीरितं यत् एकस्यां वार्तावाहिन्यां चतुर्विंशहोरापर्यन्तस्य प्रतिबन्धस्य आलोचकाः अनभिज्ञाः राजनीति प्रेरिताश्च सन्ति। जम्मू कश्मीर पंचायत कॉन्फ्रेंस इत्यस्य 30 सदस्यात्मक प्रतिनिधिमण्डलेन ह्यः नवदिल्ल्यां प्रधानमन्त्रिणा मोदिना सह मेलनं कृतम्। प्रधानमन्त्री तेभ्यः समाश्वासयत् यत् जम्मू कश्मीरस्य विकासः तस्य प्रशासनस्य प्राथमिकता वर्तते। तैल समवायैः पेट्रोल तैलस्य मूल्ये 91 पैसाः, डीजल इत्यस्य मूल्ये 80 पैसाश्च इत्यस्य वृद्धिः कृता। नूतन मूल्यानि अद्यावधि प्रवर्तितानि जातानि। भारत श्रीलंकयोर्मध्ये धीवराणां समस्यायाः समाधानार्थं सम्भाषणं समायोजितम्। विदेश कार्यमन्त्रिणा सुषमा स्वराजेन, कृषिमन्त्रिणा राधामोहन सिंहेन च श्रीलंकायाः स्वीय समकक्षाभ्यां मंगल समरवीरा महिंदा अमरवीरा इत्याभ्यां सह सम्भाषणं कृतम्। संयुक्त कार्यसमूहस्य च गठने सहमतिर्जाता। छठ पर्व अद्य आमान्यते। प्रायशः बिहारवासिभिः सम्बद्ध पर्वण्यस्मिन् सूर्यस्य आराधना क्रियते। ह्यः हिमाचल प्रदेशस्य मण्ड्यां बसयानस्य गर्तपतनात् 18 जनाः व्यापादिताः, 20 जनाश्च व्रणिताः जाताः। मुम्बयां हरियाणायाः सिरसा जनपदेऽपि मार्गदुर्घटनायां 66 जनाः कालकवलीभूताः जाताः। दीपिका ठाकुरेण अन्तिमे निमेषे कृते गोलाङ्केन भारतीय महिला हॉकी वृन्देन ह्यः रोमाञ्चकान्त्यस्पर्धायां चीनं 2-1 पराभूतम्। महिला एशिया स्पर्धा चषकश्च विजितः। वार्तावली इति साप्ताहिक संस्कृत कार्यक्रमः अद्य मध्याह्ने 12:30 डीडी न्यूज वाहिनीतः, सायं 8 च डीडी इंडिया वाहिनीतः पुनः प्रसारयिष्यते। Encounter between the West and Sanskrit was so important because it changed the history of Western linguistics, of Western understanding of languages.
वार्ता संस्करणमेतत् सम्पद्यते अधुना अभिनव वार्ताभिः सह पुनः उपस्थास्यामः भूयात् तावत् मङ्गलम्।